पुनन्त विश्वाभूतानि जातवेदा पुनेहि माम् अहमे पवित्र पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सभायिरभ्यन्तरशुचे पुण्डरीकाक्ष पुनातो पुण्डरीकाक्ष पुनातो पुण्डरीकाक्ष पुनातो वामस्ते जलमादायाः ओम केशवाय नमः ओम माधवाय नमः ओम नारायणाय नमः अस्तु प्रक्षाल्य ऋषिकेशाय नमो नमः यजमान भाले स्वस्ति तिलकं च कुर्यात् ओम स्वस्ति नेन्द्रो वत्सर्वाः स्वस्ति न पूषा विश्वव्यापयो गदिभूपयो दिवन्तरिक्षे पयोधाः पयस्पतिः प्रदिशः शन्तुमयम् ओम विष्णोर्लाटमसि विष्णोः चन्द्रपत्रेशो विष्णुः सूर्यचित्रो वैष्णवमसि विष्णवे त्वाः ओम अग्निर्देवता वाचो देवता सूर्यो देवता चन्द्रमा देवता वसो देवता रुद्रो देवता आदित्या देवता मरुतो देवता